अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यदापूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववारासि निशाकराभ्यां दौर्भाग्यदावाम्बुदमालिकाभ्यां दूरीकृतानम्रविपत्ततिभ्याम् नमो नमः श्रीगुरुपादुकाभ्यां नताययोः श्रीपतितां समीयुः कदाचिदप्यासुदरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालिकनिकासपदाहृताभ्याम् नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नृपालि मौलिव्रजरत्नकान्ति सरिद्विराजकन्यकाभ्यां नृपत्वादाभ्यां नतलोकसङ्कते नमो नम श्रीगुरुपादुकाभ्यां पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां ज्याब्धिसंशोषणबाडवाभ्यां नमो नम श्रीगुरुपादुकाभ्यां समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्याम् रमाधवाङ्घ्रिस्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वाच्छा पराणां स्वाहा स्वाहासहायाक्षदुरन्धराभ्यां स्वान्ता भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्